ओम श्री सत्यनारायण कथा। ओम श्री गणेशाय नमः। व्यासवाच एकदा नैमिषारण्ये ऋषयः स्वन्कादयः पपृच्छन्मुनयः सर्वेषु तं पौराणिकं खलु। ऋषयः प्रतयं तपशाक्यं वा प्राप्यते वाञ्छितं वचम् तत्सर्वं श्रोतुमिच्छामः कथयिष्यामः मुने। श्रुत्वाच नारदेनैवं पृष्टो भगवान् कमलापतिः षोडशे यथैवाहं तच्छ्रद्धुं समाहितः। एकदा नारदो योगी परानुग्रहकाङ्क्षया पर्यटन विविधान लोकान् मृत्युलोकम् उपागतः। ततो दृष्ट्वा जनान् शर्वान् नानान् क्लेशमन्वितान् नाना योनिष्मुत्पन्नान् क्लिश्यमानान् शोकर्मभिः केनोपायेन चेतेषां दुःख शोभेद्ध्रुवम् इति संचिन्त्य मनसा विष्णुलोकं गतस्तदा। तदा नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रगदा पद्ममाला विभूषितं नारदोवाच दृष्ट्वा तं देवदेवीशं स्तोतुं समुपचक्रमे। नमो वाग्मनसातीतरूपाय शक्तये आदिमध्यः अंतहीनाय निर्गुणाय गुणात्मने सर्वेषामादिभूताय भक्तानां मार्तिनाशिने। श्रुत्वा स्तोत्रं ततो विष्णुर्नारदं प्रतिभाषतो। श्रीभगवानुवाच किमर्थम् आगतोऽसि त्वं किं ते मनसि वर्तते कथयस्व महाभाग तत्सर्वं कथयामि ते। नारदोवाच मर्त्यलोके जनाः सर्वे नानाक्लेशसमन्विताः नाना योनिष्मुत्पन्नाः पच्यन्ते पापकर्मभिः। तत्कथं शम्येनाथ लघुपायेन तद्वत् श्रोतुमिच्छामि तत्सर्वं कृपा अस्ति यदि ते मयि। श्री भगवान उवाच साधु पृष्ठं त्वया वत्स लोकानुग्रहकाङ्क्षया यत्कृत्वा मुच्यते मोहात् त्रिविद्धं वदामि ते। व्रतम् अस्ति महत्पुण्यं स्वर्गे मर्त्ये च दुर्लभं तव स्नेहान् मया विप्रकाशः क्रियते धुना। सत्यनारायणस्यैव व्रतं सम्यक् विधानतः कृत्वा सद्यः सुखं भक्त्वा परत्र मोक्ष आप्नुयात्। तच्छ्रुत्वा भगवद्वाक्यं मुनिरो नारदो मुनिर्ब्रवीत्। नारदोवाच किं फलं किं विधानं च कृतं केनैव तद्व्रतं तत्सर्वं त्रिस्त्रात् ब्रूहि कदा कार्यं व्रतं प्रभो। श्रीभगवानुवाच दुःखशोकादिशमनं धनधान्यप्रवर्धनं सौभाग्यसन्ततिकरं सर्वत्र विजयप्रदं यस्मिन् कस्मिन् दिने मृत्यु भक्ति श्रद्धा संयुक्तः सत्यनारायणं देवं यजत्यैव निशामुखे ब्राह्मणैर्बन्ध बान्धव वैश्चैव सहितो धनं तत्प्रः नैवेद्यं भक्तितोद्देश्यपादं भक्ष्यम् उत्तमं रम्भाफलं घृतं क्षीरं गौधूमस्य च चूर्णकम् अभावे शालिचूर्णं वा शर्करा वा गुडस्तथा शपादं सर्वभक्ष्याणि चैकीकृत्य निवेदयेतो। विप्राय दक्षिणां दद्यात् कथां श्रुत्वा जनहिषः ततश्च बन्धुभिः सार्धं विप्रांश्च प्रतिभोजयेतो। प्रसादं भक्ष्येत् भक्त्या नृत्यगीतादिकम् आचरेतो। ततश्च स्वगृहं गच्छेत् सत्यनारायणं विस्मरन्। एवं कृत्य मनुष्याणां वाञ्छा श्रद्धर्वेद ध्रुवं विशेषतः कलियुगे लघुपायोऽस्ति भूतले। इति श्रीस्कन्दपुराणे श्री सत्यनारायण प्रथमोऽध्यायः। ओम नमो भगवते वासुदेवाय नमो द्वितीय अध्याय प्रारंभ। शोतवाच धान्यच्च संप्रवेक्ष्यामि कृतं येन पुरा द्विजो काश्चित् काशीपुरे रम्ये ह्रासो द्विप्रवती निर्धनः क्षुद्र डभ्यां व्याकुलो भूत्वा नित्यं बभ्राम भूतले। दुखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मण प्रिया वृद्ध ब्राह्मण रूपस्त्वं पापृच्छ द्विजं मातरः तो किमर्थं भ्रमसे विप्र महीं नित्यं शो दुःखिता तत्सर्वं श्रोतुमिच्छामि कथ्यतां द्विजोत्तमं। ब्राह्मणोवाच ब्राह्मणो अतिदरिद्रो अहं भिक्षार्थे वैभ्रमे महीं उपाय यदि जानासि कृपया कथय प्रभो। वृद्ध ब्राह्मण उपाय उवाच सत्यनारायणो वृथो वांछितार्थ फल प्रदाः तस्य त्वं पूजनं विप्रः कुरुष्व व्रतम् उत्तमम्। यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विधानं च व्रतस्यापि विप्राय भाष्यत भाष्ये यत्नतः सत्यनारायणो वृद्धस्तत्रैव अनन्तर्धीयतो तद्व्रतं संकरिष्यामि यदि उक्तं ब्राह्मणेनो वै। इति संचिन्त्य विप्रवसौ रात्रौ निद्रां न लब्धवानो ततः प्रातः समुत्थाय सत्यनारायणं व्रतं करिष्ये इति संकल्प्य भिक्षार्थं गमद्विजः। तस्मिन्नेव विप्रः प्रसुरं दप्तम् आप्तवान्। तैनेव बन्धुः सार्धं सत्यस्य व्रतम् आचरतो सर्वदुःखविनिर्मुक्तो सर्वं सम्पतो समन्वितः बभूष द्विजश्रेष्ठा व्रतस्यास्य प्रभावितः। ततः प्रभृति कालं च मासि मासि व्रतं कृतम्। एवं नारायणस्येदं व्रतं कृत्वा द्विजोत्तमः सर्वपापविनिर्मुक्तो दुर्लभं मोक्षमाप्तवान्। व्रतमस्य यदा विप्राय पृथिव्यां संकर्ष्य
विनश्यति तदैव सर्व दुःखं तु मनुजस्य विनश्यति एवं नारायणेनोक्तं नारदाय महात्मने मया तथकथितं विप्राः किमन्यत् कथयामि वः ऋषयः ऊचुः तस्माद्वि प्राच्युतं केन पृथिव्यां चलितं मुने तत्सर्वं श्रोतुमिच्छामः श्रद्धास्माकं प्रजायते श्रोतुवाच श्रद्धं मुनिः सर्वे व्रतं केन कृतं भुवि एकदा स द्विजवरो यथा विभव विस्तरहि बन्धुभिः स्वजनैः सार्धं व्रतं कर्तुं समुद्यतः एतस्मिन् तरे काले काष्ठकृता समागतमो वह काष्ठं च संस्थाप्य विप्रश्य गृहम् आयेयौ तृष्णया पीडितात्मा च ता दृष्ट्वा विप्रं कृतव्रतं प्रणिपत्य द्विजं प्राह किमिदं क्रियते त्वया कृते किं फलम् आपनोति विस्त्राद्वद्मे प्रभो विप्र उवाचो सत्यनारायणेष्येदं व्रतं सर्वे शतप्रदं तस्य प्रसादान् मे सर्वं धन्धान्याधिकं महतो तस्माद्देतद्व्रतं ज्ञात्वा काष्ठकृता अतिहर्षितः पपौ जलं प्रसादं च भुक्त्वा स नगरं ययौ सत्यनारायणं देवं मनसा इति चिन्तयतो काष्ठं विक्रयतो ग्रामे प्राप्यते चाद्य यद्धनं तेनैव सत्यदेवस्य कृष्ये व्रतम् उत्तमम् इति संचिन्त्य मनसा काष्ठं कृत्वा तु मस्तके जगां नगरे रम्ये धनिनां यत्र संस्थिताः तद्दिने काष्ठमूल्यं च द्वैगुणं प्राप्तवानशौ तथा प्रसन्न हृदयं सुपक्वं कदलीफलं शर्करा घृत दुग्धं च गौधूमस्य च चूर्णकं कृत वैकत्र शपादं च गृहीत्वा स्वगृहं ययौ ततो बन्धून् समाहूय चकार विधिना व्रतं तद्व्रतस्य प्रभावेण धनपुत्राणि तो अभवत् यह लोके सुखं भुक्त्वा च अन्ते सत्यपुरं ययौ श्री स्कंद पुराणे रेवाखण्डे सत्यनारायण व्रतं कथायां द्वितीयोऽध्यायः। ओम नमो भगवते वासुदेवाय नमो नमः। तृतीय अध्याय प्रारंभो शोतवाच पुनरग्रे प्रवक्ष्यामि श्रद्धं मुनिषत्तमः पुरा च उल्कामुखो नाम नृपश्च आसीन महामतिः जितेन्द्रियः सत्यवादी च एव देवालयं प्रति दिने दिने धनं दत्त्वा द्विजान् सन्तोषयन् सुधैः भार्या तस्य प्रमुग्धा च सरोजबध्ना सती भद्रशिला नदी तीरे सत्यस्य व्रतम् आचरतो एतस्मिन् तरे तत्र साधुरेकः समागतः वाणिज्यार्थं बहु नैर्नैकैः परिपूरितः नावं संस्थाप्य तत्तीरे जगां नृपतिं प्रति दृष्ट्वा सप्रतिनं भूपं पापृच्छ विनयान्वितः शास्त्रोवाच किमिदं कृषे कुरुषे राजनभक्तियुक्तेन चेतसा प्रकाशं कुरु तत्सर्वं श्रोतुमिच्छामि साम्प्रतमो राजोवाच पूजनं कृते साधु विष्णोरतुलतेजसा व्रतं च सौजनैः सार्धं पुत्राय वाप्ति काम्यया भूपस्य वचनं श्रुत्वा साधु प्रोवाच सादरम् सर्वं कथय मे राजन् कर्ष्येऽहं तवोदितं ममापि सन्ततिर् नास्ति होतस्तस्मात् जायते ध्रुवं ततो निवृत्तियानि जात सानन्दो गृहम् आगतः भार्यायै कथितं सर्वं कृतं सन्ततिदायकं तदा व्रतं करिष्यामि यदा मे सन्ततिर्भवेत् इति लीलावतीं प्राह पत्नीं साधु सत्तमा एकस्मिन् दिवसे तस्य भार्या लीलावती सती भर्तयुक्ता आनन्दचित्ता धनपरायणा गर्भिणी सा भवतस्य भार्या सत्यप्रसादतः दशमे मासि वै तस्याः कन्यारत्नं आजयतो दिने दिने सा बभ्रथे शुक्लपक्षे यथा शशि नाम्ना कलावती चेति तन्नामकरणं कृतं ततो लीलावती प्राह स्वामिनं मधुरं वचः न करोषि किमर्थं वै पुरा संकल्पितं व्रतं प्रति शास्त्रोवाच विवाहसमये त्वस्याः करिष्यामि व्रतं प्रिये इति भार्यां सौवास्यस्य जगां नगरं प्रति ततः कलावती कन्या बभ्रथे पितृवेश्मनि दृष्ट्वा कन्या तथा शास्त्रनगरं सखी सह मन्त्रित्वा दूतं दूतं प्रेषयामास धर्मवितो विवाहार्थं च कन्याय वरं श्रेष्ठं विचारयो तेन ज्ञाप्तश्च दूतो वशौ काञ्चनं नगरं ययो तस्माद्देकं वणिक्पुत्रं समादाय आगतो हि सा दृष्ट्वा तु सुन्दरं बालक वणिक्पुत्रं गुणान्वितं गातृभिः बन्धुभिः सार्धं परितुष्टेन चेतसा दत्तवान् साधु पुत्राय कन्यां विधिविधानतः ततो अभाग्यो शातेन विस्मृतं व्रतम् उत्तमं विवाह समये तस्यास्तेन रुष्टो अभवत् प्रभुः ततः कालेन कृतो निष्कन् विशारदः वाणिज्यार्थं तथा शीघ्रं जामातु सहितो वणिक रत्नसारपुरे रम्ये गत्वा सिन्धु समीपतः वाणिज्यं करोत् साधुर्जामात्रा श्रीमता सह
तौ गता नगरे रम्ये चंद्रकेत्रो नृपश्य च एतस्मिन्यो काले तु सत्यनारायणः प्रभु भ्रष्टप्रतिज्ञाम् आलोक्य शापं तस्मै प्रदत्तवानो दारुणं कठिनं चास्य महत् दुःखं भविष्यति। एकस्मिन् दिवसे राज्ञो धर्मादाय तस्करः तत्रैव चागतश्चौरौ वणिजौ यत्र संस्थितौ तत्पश्चात् द्वौ कान् दूतान् दृष्ट्वा भीतेन चेतसा धनं संस्थाप्य तत्रैव शतु शीघ्रम् अलक्षितः। ततो दूताः समायाता यत्रास्ते सज्जनो वणिको दृष्ट्वा नृप धनं तत्र बद्ध्वा वानीतो वणिक्षुतौ हर्षेण धावमानाश्च प्रोचुर नृप समीपतः तस्करौ द्वौ समानीतो विलोक्य ज्ञापय प्रभो राज्ञाप्तस्ततः शीघ्रं दृढं बद्ध्वा दूतार्भो स्थापितौ तु महादुर्गे महाकार्यगारि कारागारे विचारतः मायया सत्यदेवस्य न श्रुतं कैस्त्योर्वचः अतस्त्योर्धनं राज्ञा गृहीतं चन्द्रकेतुना तच्छापाचर्त्योर्गेः भार्या चैवाति दुःखितां चौरेणापहृतं सर्वं गृहे यच्च स्थितं धनम् आदि व्याधि समायुक्ता क्षुत्पाशाति दुःखिता अन्न चिंता परा भूत्वा बभ्राम च गृहे गृहे करावती तु कन्यापि बभ्राम प्रतिवासुरम्। एकस्मिन् दिवसे याता क्षुधार्थात् द्विजं मन्दिरं गत्या उपश्यत व्रतं तत्र सत्यनारायणस्य च उपविश्य कथां श्रुत्वा वरं प्रार्थितवत्यपि प्रसाद भक्षणं कृत्वा येउ रात्रौ गृहं प्रति माता कलावती कन्या कथयामास प्रेमितः पुत्री रात्रौ स्थिता कुत्र किं ते मनसि वर्तते। कन्या कलावती प्राय मातरं प्रति शत्रुं ध्वजाले व्रतं मातृतुष्टं वाञ्छित सिद्धिदम् तच्छ्रुत्वा कन्यका वाक्यं व्रतं कर्तुं समुद्यता सा मुदा तु वणिक् भार्या सत्यनारायणस्य च व्रतं चक्रे शैव साध्वै बन्धुः ईशोजनैः स भर्तृजामातरौ क्षिप्रमागच्छेतां सोमाश्रमम् अपराधं च मे भर्तृजामातौ क्षन्तुर्महर्षि व्रतेनानेन तुष्टौ वसौ सत्यनारायणः पुनः दर्शयामास स्वप्नं हि चन्द्रकेतुं नृपोत्तमं वन्दिनौ पहुँचे प्रातर्वणिजौ नृपसत्तमं देयं धनं च तत्सर्वं गृहीतं यत् वा अधुना नो चेत् त्वां न शिष्यामि साराज्यधनपुत्रकम् एवमाभाष्य राजानं ध्यानगम्यो भवत् प्रभुः। तथा प्रभात समये राजा च स्वजनैः सह उपविश्य सभा मध्ये प्राह स्वजनं स्वप्नं जनं प्रति बद्धौ महाजनौ शीघ्रं मोचयतु परीक्षितौ इति राज्ञो वचः श्रुत्वा मोचयित्वा महाजनौ शमानीय संप्रस्याग्रे प्राहुस्ते विनयान्वितः आनीतौ द्वौ वणिक्पुत्रौ मुक्तौ निकटबन्धनात् ततो महाजनौ नत्वा चन्द्रकेतुं नृपोत्तमं विस्मरन्तु पूर्ववृत्तान्तं नो चतुर्भय बृहबलौ राजा वणिक्षुतौ वीक्ष्य वचः प्रोवाच सादरं दैवात् प्राप्तं महद्दुःखम् इदानीं नास्ति भयं तदा नगट सत्यागं क्षौरकर्माद्य कार्यत वस्त्रालङ्कारकारकं दत्त्वा परितोष्य नृपश्चितौ पुरस्कृत्य वणिक्पुत्रौ वचसा तोष्यति भृशमो पुरानीतं तुं यद् द्रव्यं द्वैगुणीकृत्य दत्तवानो प्रोवाच ततो राजा गच्छ साधो निज आश्रमं राजानं प्रणिपत्याः गन्तव्यं तत्प्रसादतः यत् युक्त्वा तो महावैश्यो जग्मतु स्वगृहं प्रति। इति श्री स्कन्दपुराणे रेवाखण्डे सत्यनारायण व्रतकथायां तृतीयोऽध्यायः। नमः। चतुर्थ अध्याय प्रारंभ। शोतवाच यात्रां तु कृतवान् साधु मंगलायन् पूर्विकां ब्राह्मणेभ्यो धनं दत्त्वा तदा तु नगरं ययौ यद्दूरे गते साधु सत्यनारायण प्रभो जिज्ञासां कृतवान् साधो किमस्ति तव नौषधं ततो महाजनो मत्यो हेलिया च प्रहस्य वै कथं पृच्छसि भोदण्डं मुद्रां नीतुं किमिच्छसि लतापुत्रादिकं चैव वर्तते तरुणं मम निष्ठुरं वचः श्रुत्वा सत्यं भवतु ते वचः। एवं मुक्त्वा आगता शीघ्रं दण्डी तस्य समीपतः कियत् दूरे ततो गत्वा स्थितः सिन्धु समीपतः गते दण्डिनी साधुश्च कृत नृत्य क्रियस्तथा उत्थितां तरुणीं दृष्ट्वा विस्मयं परमं येउ दृष्ट्वा लतादिकं चैव मूर्छितोऽन्यपतद्भुवि लब्धसंज्ञो वणिक्पुत्रश्च चिन्तान्वितो अभवत्। तदा तु दुहितुः कान्तो वचनं चेदं ब्रवीत् किमर्थं क्रियते शोकः शापो दत्तश्च दण्डिना शक्यते तेन सर्वं हि कर्तुं चात्र न संशयः अतश्च शरणं
त्वां यामो वाञ्छितार्थो भविष्यति जामातुर्वचनं श्रुत्वा तत्सकाशं गतस्तदा दृष्ट्वा च दण्डिनं भक्त्या नत्वा प्रोवाच सादरं क्षमस्व च अपराधं मे यदि उक्तं सन्निधौ एवं पुनः पुनः नत्वा महाशोकाकुलोऽभवत् प्रोवाच वचनं दण्डी बिलपन्तं विलोक्य च मारोतु हि शृणोतु मम वाक्यं नं पूजा बहिर्मुखा मम वाक्या च दुर्बुद्धे लब्धं दुःखो मुहुर्मुहा च तत् श्रुत्वा भगवद्वाक्यं स्तुतिं कर्तुं समुद्यतः शादुर्वाच त्वन्मया मोहिताः सर्वे ब्रह्मास्त्रिदुःखा न जानन्ति गुणानं रूपं तवाश्चर्यमिदं प्रभो मोरोऽहं त्वां कथं जाने मोहितस्थो मायया प्रसीद पूजयिष्यामि यथा विस्तरे पुरा वित्तं च तत्सर्वं त्राहि मां शरणागतं श्रुत्वा भक्तियुतं वाक्यं प्रतुष्ट्वा जनार्दन वरं च वाञ्छितं दत्त्वा तत्रैवान्तर्तते हरिं ततो नामं समारोह दृष्ट्वा वित्तप्रपूरितां कृपया सत्यदेवस्य सफलं वाञ्छितं मम इति उक्त्वा सोजनैः शारदं पूजां कृत्वा यथाविधि हर्षेण चाहवत् पूर्णः सत्यदेव प्रसादतः नामं संयोज्य यत्नेन स्वदेशं गमनं कृतं साधुर्जामात्रं प्राय पश्यरत्नपुरीं मम दूतं च प्रेषयामास निजभित्तस्य रक्षकं ततो वशो नगरं गत्वा साधुभार्यां विलोक्य च प्रोवाच वाञ्छितं वाक्यं नत्वा बद्धाञ्जलिस्तदा निकटे नगरस्यैव जामात्रा सहितो वणिको आगतो बन्धुवर्गैश्च वित्तैश्च बहुभिर्युतां युतः श्रुत्वा दूतमुखाद् वाक्यं महाहर्षपति सति सत्यपूजां तथा कृत्वा प्रोवाच तनुजां प्रति व्रजामि शीघ्रम् आगच्छ साधुशं दर्शनाय च इति मातृवचः श्रुत्वा व्रतं कृत्वा समाप्य च प्रसादं च परित्यज्य गताशापि पतिं प्रति तेन हृष्टा सत्यदेवो भर्तारं तृणं तथा संयत्य चाधनैः सार्धं जले तस्याहो मज्जतो तथा कलावती कन्या नावलोक्य निजं पतिं शोकेन महिता तत्र रुदन्तीं चापदद्भुवि दृष्ट्वा तथा विधां नामं कन्या च बहु दुःखितां वीतेन मनसा साधु किमाश्चर्यमिदम् भवेत् चिन्त्यमानाश्च ते सर्वे बहुवस्त्रिवाहिकाः ततो लीलावती कन्या दृष्ट्वा सा विललापादि दुःखेन भर्तारं चेदं ब्रवीत् इदानीं नौक्या सार्धं कथं सोऽहु अलिक्षता न जाने कस्य देवस्य हेल्या चैव सा हृता सत्यदेवस्य महात्म्यं ज्ञातो वा केन शक्यते इति उक्त्वा विललापै ततश्च सौजनैः च ततो लीलावती कन्या क्रोडे कृत्वा रोधः तथा कलावती कन्या नश्च स्वामिनी दुःखिता गृहीत्वा पादुके तस्यानुगन्तुं च मनोदधे कन्यायाश्चर्यं दृष्ट्वा सभार्यः सज्जनो वणिक् अतिशोकेन सन्तप्य चिन्तयामास धर्मतां हृतं वा सत्यदेवेन भ्रान्तोऽहं सत्यमाया सत्यपूजां करिष्यामि यथा विस्तरे इति सर्वान् समाहूय कथयित्वा मनोरथं नत्वा च दण्डवत् भूमौ सत्यदेवं पुनः पुनः ततस्तु दृष्ट्वा सत्यदेवो दीनानां परिपालकः जगावचनं चैनं कृपया भक्तवत्सलां ते कृत्वा प्रसादं ते कन्यापतिं दृष्टुं समागताम् अतो वा दृष्टो भवतस्याः कन्यकायाः पत्रद्वयं गृहं गत्वा प्रसादं च भुक्त्वा सा याति चेत् पुनः लब्धभर्तृं श्रुता साधु भविष्यति न संशयः कन्यका तादृशं वाक्यं श्रुत्वा गगनमण्डलात् क्षिप्रं तदा गृहं गत्वा प्रसाद च भोजशा पश्चात् सा पुनरागत्य ददर्शं सौजनं प्रतिं तथा कलावती कन्या जगात् पितरं प्रति इदानीं च गृहं यामि विलम्बं कुरुषे कथं तच्छ्रुत्वा कन्यका वाक्यं सन्तुष्टो वणिक्सुतः भोजनं सत्यदेवस्य कृत्वा विधिविधानतः धनैर्बन्धुगणैः सार्धं जगाम निर्मन्दिरं पौर्णमास्यां च संक्रान्तो कृतवान् सत्यस्य पूजनं यह लोकसुखं भुक्त्वा चानन्दे सत्यपरं यो वैष्णवानां प्राप्य गुणत्रय भृतं कथायां चतुर्थोऽध्यायः जय ओम नमो भगवते वासुदेवाय नमः पंचमोऽध्याय प्रारंभ शोतवाच धान्यच्च प्रवक्ष्यामि श्रद्धं मुनिषत्तमया तुंगधरो राजा प्रजापालं तत्प्रहत् प्रसादं सत्यदेवस्य ते कृत्वा दुःखमवाप्स्यः एकदा शावरं गत्वा त्वावद्विधान् पशून् आगत्य पटमूलं च दृष्ट्वा सत्यस्य पूजनं गोपाः कुर्वन्ति सन्तुष्टाः भक्तियुक्ता शावन्धवा राजा दृष्ट्वा तु दर्पेण नागत्वा नन्मांशः ततो गोपगणाः सर्वे प्रसादं निप्सन्निधौ संस्थाप्य पुनरागत्य भुक्त्वा सर्वे यथेप्सितं तथा प्रसादं संत्यज्य राजा दुःखमाप्स्यः तस्य पुत्रशतं नष्टधन्धान्यादिकं च यत् सत्यदेवेन तत्सर्वं नाशितं मम निश्चितम् अतस्त्रैव गच्छामि यत्र कुलवश्य पूजनम्
मनसा तु विनिश्चिन्ति येव गोपालशनितो ततो शौ सत्यदेवस्य पूजां गोगणेशः भक्ति श्रद्धान्वितो भूत्वा चकार विद्वान् नृपः सत्यदेव प्रसादेन धनपुत्रान्वितो अभवत् यह लोके सुखं भुक्त्वा चान्ते सत्यपरं येहु या इदं कृते सत्यव्रतं परं दुर्लभं श्रृणोति च कथां पुण्यां भक्तियुक्तः फलप्रदाम् धन धान्यादिकं तस्य भवेत् सत्यप्रसादतः दरिद्रो लभते वित्तं बद्धो मुच्येत् बन्धनात् भीतो भयात् प्रमुच्येत् सत्यमेव न संशयः ईप्सितं च फलं भुक्त्वा चान्ते सत्यपरं व्रजेत् इति वः कथितः विप्राय सत्यनारायण व्रतम यत् कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः विशेषतः कलियुगे सत्य पूजा फलप्रदा केचित् कालं वदिष्यन्ति सत्यमीशं तमेव च सत्यनारायणं केचित् सत्यदेवं तथा परे नानारूपधरो भूत्वा सर्वेषामीप्सितप्रदं भविष्यति कलौ सत्यव्रतरूपी सनातनः श्रीविष्णुनाः धृतं स्वरूपं सर्वेषामीप्सितप्रदं या इदं पठते नित्यं शृणोति मुनिसत्तमाय तस्य नश्यन्ति पापानि सत्यदेव प्रसादतः व्रतं येस्तु कृतं पूर्वं सत्यनारायणस्य च तेषां त्वपर्जन्मानि कथयामि मुनीश्वराय शतानंदो महाप्राज्ञः सुदामा ब्राह्मणो अभूत् तस्मिन् जन्मनि श्रीकृष्णं ध्यात्वा मोक्षमुवापः काष्ठभार बहो बिल्लो गहराजो बहुः तस्मिन् जनि संसेव्य रामं मोक्षं जगाम वै उनका मुखो महाराजो नृपो दशरथो अभवत् श्री रंगनाथं संपूज्य वैकुंठ श्री वैकुंठं तदागमतो धार्मिका सत्य संधस्य साधुर्मूर्ध्वजो अभवत् देहार्धं कैश्चित्वा दत्वा मोक्षमवापः तुंगध्वजो महाराजः स्वयं भूत पवित्कल सर्वान् भागवतान् कृत्वा श्री वैकुंठं तदागमतो वंदे वेदांत कर्पूर चामी कर करंडकम रामानुजाचार्यं चूड़ामणिर्महिर्निशम् श्री सत्यनारायण भगवान की जय। बोली श्री सत्यनारायण भगवान की जय। ओम नमो भगवते वासुदेवाय नमो नमः।